కౌసల్యాసు ప్రజారామోత్ సం ప్రవర్తీ కర్తవ్యం దూరకర్తవ్యం దైవమాన్కసల్యాసు ప్రజారామ పూర్వా ఘా ప్రవర్త ఉత్తిష్ట నరజా దూరకర్తవ్యం దైవమాన్వికం उत्तिष्ठ तिष्ठ गोविन्द बुद्धिष्ठ गरुडध्वजा उत्तिष्ठ कमलान्ता त्रैलोज्यं मङ्गलं गुरु उत्तिष्ठ तिष्ठ गोविन्द बुद्धिष्ठ गरुडध्वजा उत्तिष्ठ कमलान्ता त्रैलोज्यं मङ्गलं गुरु मात समस्त जगताम् मधुकैदभारे वक्षो विहारिणि मराहर दिव्यमूर्ते श्रीस्वामिनिश्चित जनप्रियदानशीले श्री वेङ्कटे दयिते तव तु प्रभातम् मातस्तमस्त जगताम् मधुकैदभारे मक्षो विहारिणि मनोहर दिव्यमूर्ते श्रीस्वामिनि स्मितजन प्रियदानशीले श्रीवेङ्कटेश दयिते तव सुप्रभातम् तव सुप्रभातमरविन्दलोचने भवतु विधिशङ्करम् नव निताभिदर्शिते पृषकैलनाथदयिते दजानि ते अस्यापि सप्त ऋषजस्त उपास्य सन्ध्याम् आकाशसिन्धुकमलानि मनोहराणि त्रिशखर विभो तवतु प्रभातम् पञ्चाननाभ्य भव तन्मुखवासवाद्या वैविक्रमादिदलितम् विबुधास्तुवन्ति भागापति स्पठति वा सरशुद्धिमानात् च दादृशाखर विभो तवतु प्रभातम्

युत्रा लखिशुका शुक्लम्बरधरं विष्णुं शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये व्यासं वसिष्ठनप्रतारं शक्ते स्तोत्रमकल्मषम् पराशरात्मजं वन्दे शुकतातम् तपोनिधिम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वविष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे